जय गुरुजी। अथ श्री शिव महापुराणे पंचम्या उमा संहिता अथ द्वाविंशोऽध्यायः। व्यास उवाच विधिं तात वदेदानीं जीवजन्म विद्यानत गर्भे स्थितिं च तस्यापि वैराग्यार्थ मुनीश्वर। सनत्कुमार उवाच शृणु व्यास समासेन शास्त्रसारमशेषत वदिष्यामि सुवैराग्यं मुमुक्षुर्भवबन्धकृत्। पापपात्रस्य मध्ये तु पृथगन्नं पृथक् जलम् अग्नेरूर्ध्वं जलं स्थाप्यं तदन्नं च जलोपरि जलस्याद्य स्थितं वाग्निं वायुस्तु दमते शने वायुना दम्यमानोऽग्निर्युष्णं करुते जलं तदन्नमुष्णतो येन समन्तापच्यते पुनः द्विधा भवति तत्पक्वं पृथक् कीटं पृथग् रस मैलेर्दाशमभिकीटं भिन्नं देहाद्बहिर्भवेत् रसस्तु देहे सरति स कुष्ठस्तेन जायते कर्णाक्षी नासिका जिह्वा दन्ताशिष्णो गुदं नखा मलाश्रय कफस्वेदो विस्मृत्रं द्वादश स्मृता यत्पद्वे प्रतिबद्धाश्च सर्वनाय समन्तत ज्ञेया रसप्रवाहिन्यस्तत्प्रकारं ब्रुवे मुने तासां मुखेषु तं सूक्ष्मं प्राणस्थापयते रसं रसेन तेन नाडीस्था प्राणं पूरयते पुनः पुनः प्रयान्ति सम्पूर्णास्ताश्च देहं समन्तत ततः स नाडीमध्यस्थ शरीरेणात्मना रस पच्यते पच्यमानाच्च भवेत्पाकद्वयं पुनः त्वकयितया वेष्टयते पूर्वं रुधिरं च प्रजायते रक्ता लोमानिमासं च केशास्नायुश्च मांसत स्नायुतश्च तथा स्थितिनी नखा मज्जास्थिसंभवा मज्जाकारणवैकल्यं शुक्रं हि प्रसवात्मकम् इति द्वादशधान्यस्त परिणाम प्रकीर्तित शुक्रोन्नाज्जायते शुक्रा दिव्यदेहस्य संभव ऋतुकाले यदा शुक्रं निर्दोषं योनिसंस्थितं तदा तद्वायुसंपृष्टं स्त्रीरक्तेनैकतां व्रजेत् विसर्गकाले शुक्रस्य जीवकारणसंयुत संवृतप्रि प्रविशेद्योनि कर्मभिस्यै नियोजित तच्छुक्रक्तमेकस्थमेका हात्कलिलं भवेत् पञ्चरात्रेण कलिलं बुद्रुदाकारतां व्रजेत् बुध सत्परात्रेण मासपेशी भवेत् पुनः ग्रीवाशिरश्च स्कन्धो च पृष्ठवंस्तथोदरं पाणिपादं तथा पार्श्वे कोटिर्गात्रं तथैव च द्विमासाभ्यन्तरेणैव क्रमशः सम्भवेदिह त्रिभिर्मासै प्रजायन्ते सर्वे अंकुरसन्ध्यय मासैश्चतुर्भिरगुल्य प्रजायन्ते प्रथाक्रमः मुखं नासा च तकर्ण च मासै पञ्चभिरेव च दन्तपक्तिस्तथा व्यूहो जायते च नखा पुनः कर्णयोस्तु भवेत् छिद्रं षण्मासाभ्यन्तरेण तु पायुर्मेहमुपस्थं च नाभिष्वाम्भ्युपजायते सन्धयो ये च गात्रेषु मासैर्जायन्ति सप्तभिः अङ्गप्रत्यङ्गसम्पूर्णं परिपक्वसतिष्ठति उदरे मातुरा राशन्नो
जायरो मुनिसत्तमं मातुराहारचौर्णेय षड्विधेन रसेन तु नाभिनालनिबध्वेन वर्धते स दिने दिने ततः स्मृतिं लभेञ्जीव सम्पूर्णेऽस्मिन् शरीरके सुखं दुःखं विजानाति निद्रास्वप्नं पुराकृतं मातृष्वाहं पुनर्जात पुनर्भृत नानायोनि सहस्राणि मया दृष्टानि जायता अधुना जातमात्रोऽहं प्राप्तसंस्कार एव च श्रेयो मुना करिष्यामि येन गर्भेण सम्भव गर्भस्थश्चिन्त यन्वेव महं गर्भाद्विनिसृत अन्वेष्यामि शिवज्ञानं संसारविनिवर्तकम् एवं स गर्भदुःखेन महता परिपीडित जीवकर्मवशादास्ते मोक्षोपायं विचिन्तयन् यथा गिरिवराक्रान्त कञ्चिद् दुःखेन तिष्ठति तथा जरायुणा देहि दुःखं तिष्ठति वेष्टित पतितसागरे दद्मो दुःखमास्ते समाकुल गर्भोदकेन सिक्तांग सर्वदा कुलितस्तदा लोहकुम्भे यथा न्यस्त पञ्चते कश्चिदग्निना गर्भकुम्भे तथा क्षिप्त पञ्चते जठराग्निना शुचिभिरग्निवर्णाभिर्नर्भिन्यस्य निरन्तकम् यद्दुःखं जायते तस्य तत्र संस्थस्य चाधिकं गर्भावासात् परं दुःखं कष्टं नैवास्ति कुत्रचित् देहिनां दुःखबहुलं सुघोरमतिसङ्कटम् इत्येतत् सुमहद्दुःखं पापिनां परिकीर्तितं केवलं धर्मबुद्धीनां सप्तमासैर्भवस्तदा गर्भात् सुदुर्लभं दुःखं योनियन्त्रनिपीडनात् भवेत् पापात्मनां व्यास न हि धर्मयुतात्मनाम् इक्षुवत्पीडयामानस्य यन्त्रणैव समन्तत शिरसातायमानस्य पापमुद्ररकेण च यन्त्रेण पीडिता यद्रन् निसारास्युस्तिला क्षणात् तथा शरीरं निसारं योनियन्त्रनिपीडनात् अस्थिपादतुलास्तम्भं स्नायुबन्धेन यत्रिकं रक्तमांसमृदादीप्तं वेण्मूत्रद्रव्यभाजनं केशरोमनखच्छन्नं रोगायतनमातुरं वदनैकमहाद्वारं गवाक्षाष्टकभूषितम् ओष्ठदयकपाटं च तथा जिह्वार्गलान्वितं भोगतृष्णा तुरमूढं रागद्वेषवशानुगं संवर्तितागप्रत्यङ्गं जरायुपरवेष्टितं सङ्कटेनाविविक्तेन योनिमार्गेण निर्गतं वेण्मूत्ररक्तसङ्क्ताङ्गं विकोशिकसमुद्रवम् अस्थिपञ्जरविख्यातं स्वेज्ञेयं कलेवरं शतत्रयं यष्ठयधिकं पञ्चपेशीशतानि च सार्ध्वाभिस्तिसृभिश्छन्नं समन्ताद्रोमकोटिभिः शरीरं स्थूलसूक्ष्माभिर्दृश्यादृश्या हिता एतावती भिन्नाभिः कोटिभिस्तत्समन्तत अस्वेदमधुभिर्याभिर्तस्य स्रवते बहिः द्वात्रिंशदशना प्रोक्ता विशन्तिश्च
नखा स्मृता पितस्य कूडवं यज्ञं कफस्यार्थाटकं मृतं वसायाश्च फलं 20 तद्वर्धं कपिलस्य च पञ्चार्ध्वतु तुला ज्ञेया फलानि 10 मेधस फलत्रयं महारक्तं मज्जयश्च चतुर्गुणं शुक्रोर्ध्वं कूडवं ज्ञेयं तद्विजं देहिनां बलम् मासस्य चैकपिण्डेन फलसाहस्रमुच्यते रक्तं फलशतं ज्ञेयं विण्मूत्रं प्रत्यमाणत अज्जलयश्च चत्वारो मुनिसत्तम इति दे गृहं एतन् नित्यस्था नित्यमात्मन अविशुद्धं विशुद्धस्य कर्मबन्धाद्विनिर्मितम् इति श्री शिवमहापुराणे पंचम्यां उमासंहितायां देहोत्पत्तिवर्णनं नाम 22 अध्यायः। जय गुरुजी।